अस्तु मुद्रणम् आरब्धम्। ॐ वक्रतुंड महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। महोदय भवान् आरभतु आरभस्व मालती कक्षां प्रति अनन्तरम् अन्ये विषयाः यदि सन्ति चेत् अहं वदामि निश्चयेन। अस्तु महोदय, धन्यवादः। किञ्चित् स्क्रीन् शेर् करोमि, केचन स्लैड्स् सन्ति। अस्तु, भवन्तः द्रष्टुं शक्नुवन्ति किल? शक्यते। आं महोदय। अस्तु, अस्तु, सर्वेभ्यो मालती कक्षायां स्वागतम्। मालती कक्षा आर्ष सेवा केन्द्रम् इति संस्थायाः तृतीयस्तर संस्कृतकक्षा अस्ति। अत्र वयं संस्कृतस्य किञ्चित् प्रौढप्रयोगान् तेषाम् अध्ययनं कुर्मः। अस्तु, अहं किञ्चित् प्रथमं परिचयं किञ्चित् कारयामि। एतस्याः कक्षायाः परिचयं किञ्चित् कारयामि। तदनन्तरं कक्षायाः पूर्वापेक्षिताः अंशाः के इति पश्यामः। प्रीरेक्विसिट्स् किम् इति पश्यामः। अनन्तरं किञ्चित् पठने प्रविशामः। अस्तु, प्रथमम् एतस्याः कक्षायाः परिचयः। जयकुमार महोदयः अग्रे वदिष्यति, परन्तु आर्षसेवाकेन्द्रस्य संस्कृतवर्गाः सन्ति संस्कृतपठनार्थं। जयकुमार महोदयः एव शिक्षकः अस्ति, परन्तु अस्मिन् वर्गे अस्य वर्गस्य चालनम् अहं करोमि। संस्कृतवर्गाः अत्र त्रयः सन्ति। सस्यम् इति प्रथमस्तरीयकक्षा, लता इति द्वितीयस्तरीयकक्षा, मालती इति तृतीयस्तरीयकक्षा अस्ति। इदानीं वयं मालती कक्षायां स्मः। संस्कृतभारत्याः दूरस्थशिक्षणपाठ्यक्रमे डिस्टेन्स् लर्निङ्ग् प्रोग्राम् इति अस्ति। तस्मिन् वयं जानीमः, प्रायः ये संस्कृतभारत्याः परिचयं प्राप्तवन्तः ते जानन्ति यत् स्तरचतुष्टयम् अस्ति तत्र। प्रथमम् अस्ति प्रवेशः इति, द्वितीयं परिचयः, तृतीयं शिक्षा, चतुर्थं कोविदः इति। एवं चत्वारः स्तराः सन्ति। अस्याः कक्षायाः एकः उद्देशः अस्ति, वन् ऑब्जेक्टिव अस्ति। संस्कृतभारत्याः परीक्षां वयम् अन्ते स्वीकुर्मः। प्रायः ये सस्यम् इति कक्षायां सन्ति ते
प्रवेशः इति परीक्षां लिखन्ति अन्ते। लता इति कक्षायां ये भागं वहन्ति ते परिचयः इति परीक्षां लिखन्ति। वयं तु इदानीं मालती इति कक्षायां स्मः, अतः शिक्षा इति परीक्षां वयं लिखामः अन्ते। एकः उद्देशः, परन्तु अहं वक्ष्यामि मालती अपि च शिक्षा इति स्तरेषु मुख्यः अंशः अस्ति भाषायाः प्रयोगः। इतोपि प्रौढप्रयोगाः के के, अड्वान्स्ड् यूसेजेस्, ये अंशाः पूर्वं पठिताः सन्ति, इत्युक्ते प्रवेशः परिचयः ये पूर्वं लिखितवन्तः ते जानीयुः यत् अनयोः कक्षयोः वयं बहून् विषयान् जानीमः, पठामः, विभक्तिविषये, क्रियापदविषये, अपि च प्रत्ययानां विषये कथाः पठामः। एवं बहवः अंशाः सन्ति यान् वयं पठामः। शिक्षा इति स्तरे एतेषां सर्वेषाम् अपि प्रयोगानां अस्तु, एतेषामपि सर्वेषाम् अंशानां प्रयोगः भवति। It is a practical application of all of these concepts learnt before coming together. शिक्षा इति स्तरे नूतनाः पाठाः बहवः न सन्ति. There are not so many new lessons at the Shiksha level as there are learning usages and prayoga of already known concepts in areas such as Anvaya Rachana. एवं एतत् सर्वम् अहं पुनः वक्ष्यामि, विस्तरेण किञ्चित् वक्ष्यामि, परन्तु अत्र परिचयः। अस्तु, मालती इति तृतीयः स्तरः, शिक्षा परीक्षा निमित्तं वयं पठामः। अस्तु, सो एषः मुख्यः अंशः। सो एषा कक्षा संस्कृतमाध्यमेन चाल्यते. So this class will be conducted mainly प्रथमतया संस्कृतमाध्यमेन भवति. It will be conducted mainly in Sanskritam medium. Of course, tatra English भाषायाम् अपि वदामः यत्र प्रश्नाः सन्ति, अंशः स्पष्टः नास्ति इति चेत् निश्चयेन इंग्लिश भाषायाम् अथवा अन्यासां भाषायाम् अपि वयं चर्चां कर्तुं शक्नुमः, परन्तु the default is संस्कृत माध्यमेन. At this point, I want to ask the class, those who are in the class, एकनिमिषम् अहं स्क्रीन् शेर् स्थगयामि. So those who are here, ये अत्र उपस्थिताः सन्ति, are you comfortable with the Sanskritam medium? In order to at least understand the lessons, are you able to, will you be able to follow? So I want to ask the class. Hema Mahodaya, कृपया वदतु. I am quite comfortable in understanding. Only thing right now I'm not able to speak because I'm taking the Sanskrit after nearly 49 years. I studied when I was in school, but I had studied quite a lot. But nearly 49-50 years after that, now I'm taking it up. But I can understand. When you speak in Sanskrit, I can understand every word.
Only thing I may not be able to reply immediately. I'll work on it. But I can understand. If the instructions are in Sanskrit, I'm quite comfortable. उत्तमम् उत्तमम् अत्र Thank you. श्रवण शक्तिः एव मुख्य अंशः भाषणम् अभ्यासेन आगच्छति we will try to also improve our भाषणं skills but it will come with I'll work on it. अस्तु अन्येषां मतिः उत्तम आलोचना महोदय अस्तु भानु महोदय अहं सन्नद्धः अहमपि सन्नद्धः जानीमः अहं सन्नद्धः उत्तमम् अहमपि किञ्चित् कर्तुं प्रयत्नमपि अस्तु महोदय मया अपि शक्यते उत्तमम् अस्तु अत्र अस्माकम् एका प्रार्थना अस्ति एषा कक्षा इंटरैक्टिव भवति परस्परं चर्चा भवति अतः यथाशक्यं कृपया कैमरा उद्घाटयन्तु if possible if not inconvenient we request everyone to have the camera on so everyone can see each other and participate in the class more freely iti eka prarthana asti astu idanim vayam ekam kurmah swaswa parichayam kurmah so we will introduce ourselves and just give a brief background of where you have read Sanskritam, kutra patitavantah athava kiyat kalam patitavantah pariksha iti for example praveshah athava parichayah etadrishan parikshan purvameva likitavantah va general introduction about yourselves. It can be in Sanskritam. I would be very happy if you can attempt to speak in Sanskritam for those who don't have prior experience. Others can speak in English, no issue. अतः वयं किञ्चित् प्रारम्भं कुर्मः. अहम् एकं वदामि. अत्र बहवः छात्राः सन्ति ये अस्माकं सस्यं लता कक्षयोः भागं गृहीतवन्तः. There are many students who already have taken part in our sasyam and lata class. Parantu नूतनाः छात्राः अपि सन्ति. अतः सर्वेषाम् अपि परिचयं स्वस्वपरिचयं कुर्मः. अहं नाम वदामि. कृपया भवन्तः अपि वदन्तु. अहं मम परिचयं प्रथमं कारयामि किञ्चित्. मम नाम हैवर्धः. अहं विद्यालये पाठशालायां बाल्यकाले संस्कृतं किञ्चित् अधीतवान्. परन्तु तत्र व्याकरणदृष्ट्या एव अस्ति किल. अस्माकं विद्यालयेषु भारतेषु विद्यालयेषु वयं किं पठामः रटनमेव कुर्मः. कण्ठस्थीकरणमेव तत्र मुख्यः अंशः. अतः रामः रामौ रामाः रामं रामौ रामाणे एवम् अथवा पठामि पठावः पठामः एवं तत्र अहं ज्ञातवान्. परन्तु वर्षद्वयात् पूर्वं अहं संस्कृतभारत्याः परिचयं प्राप्तवान्. तत्र
सम्भाषण शिबिरं गतवान् 10 days spoken संस्कृतं शिबिरम् इति आसीत् तत्र गत्वा किञ्चित् संस्कृत सम्भाषणस्य अभ्यासं कर्तुम् आरब्धवान् ततः परम् अत्र जयकुमार महोदयस्य कक्षासु अपि भागम् ऊढवान् लता कक्षाम् अपि अहं छात्रः आसम् तथा मम संस्कृतपठनं प्राचलत् अस्तु अहम् इदानीं सान् होसे इति परिसरे सान्टा क्लारा इति नगरे कैलिफोर्निया प्रदेशे अमेरिका देशे वसामि वस्तुतः अहं चेन्नै नगरतः अस्मि अस्तु धन्यवादः सजीव महोदय भवान् कृपया स्वपरिचयं करोति वा मम नाम सजीवः अहम् इदानीं कोलम्बस् नगरे वसामि अमेरिकादेशे ओहायो राज्ये कोलम्बस् नगरे वसामि वर्षद्वयात् पूर्वं जयकुमार महोदयस्य सस्यं कक्ष्याम् अहं योजितवान् ततः परम् अहम् इदानीं सस्यमपि लताकक्ष्याम् अहं योजितवान् परीक्षामपि कृतवान् संस्कृतभाषायां सम्भाषणं कर्तुं सम्यक् सम्भाषणं वार्तालापं कर्तुं न शक्तवान् परन्तु अहं प्रयत्नं करोमि इदानीं भवान् शक्नोति एव अस्तु धन्यवादः हेमा महोदय भवती कृपया See, I am Hemavati Shankar. I am basically from Bombay. Right now, I am visiting Seattle. I am in Seattle with my son. I had studied Sanskrit when I was a young girl. As a private student, we had a Sanskrit teacher with whom I learned. But I am picking up after so many years, nearly 49, 50 years. So, but whatever I had learned, the grammar and everything, it's still there somewhere in the back of my mind. But spoken Sanskrit, I have to now look for the words. I have to search for them. But I think over the classes, I think I will pick up. I'll make an attempt to, but I can understand everything. I've come for probably about 6 months. I may stay here. So I've not done any course before. I thought since I had a basic knowledge, I thought I will enroll for this class. Except for spoken Sanskrit, I think the rest, I think I should be able to manage. Spoken Sanskrit, I will attempt, I will make an attempt, and I will slowly get out of my fear and I will start talking. Thank you so much. अस्तु उत्तमं धन्यवादः महोदय नरेश भाटिया महोदय भवान् कृपया किञ्चित् वदतु नमस्ते मम नाम नरेश भाटिया I had studied Sanskrit in school level, but after that everything was forgotten. And now for the last few years, I have been involved with the Sanskrit Bharati here at Columbus, Ohio. And I have been studying different books in Sanskrit. And I have cleared Pravesha exam also. Now I am preparing for a Parichaya. Uttamam, uttamam. I have attended several Shibirams, Jahnavi Shibiram, Gangotri Shibiram, and all that. Samyak, bahu samyak. Atra bhavan nyasyati. There are many more students from Columbus, Ohio here. Astu. Agre pashyamah. धन्यवादः नरेश महोदय अस्तु वेंकटराम महोदय भवान् कृपया स्वपरिचयं करोतु अहं संस्कृतेन वक्तुं प्रयत्नं करोमि
प्रमादान् सन्ति चेत् क्षम्यताम्। मम नाम वेङ्कटरामन् इति ज्ञातम्। अहं चेन्नैनगरे पुत्र्या सह वसामि। सा मां सम्यक् पालयति, यतः मम पत्नी मया सह नास्ति। मह्यम् एका पुत्री एकः पुत्रः स्तः। किञ्चित् तु मत् संस्कृतम् उद्भवति सर्वं महोदय जयकुमारस्य दया एव। मम सुतः US देशे वसति, कैलिफोर्निया देशे। संस्कृतं ज्ञानं मयि स्वल्पम् एव, परन्तु प्रयत्नम् एव करोमि वक्तुं। मम सुतः वसति, हे पितः बहिः न गच्छतु, कोरोना समये इति वदति। अहं बहिः न गच्छामि, परन्तु सः सुतः 2 दिने अनन्तरं US प्रति गच्छति, परन्तु अहं तया सह गन्तुं न शक्नोमि। प्रायः 2-3 मास अनन्तरं शक्नोमि इति चिन्तयामि। अभी चेन्नैनगरे वसामि। पूर्वम् अहं हैदराबाद बेङ्गलूर् सिटी मध्ये अवसम्। धन्यवादः। उत्तमं महोदय, भवतः प्रयत्नः श्लाघनीयः एव। सम्यक्, बहु सम्यक् संस्कृतेन उक्तवान्। धन्यवादः। अग्रे भाग्या महोदय कृपया वदति वा? सर्वेभ्यः नमस्कारः। मम नाम भाग्या। अहमपि 2 वर्षतः जयकुमार महोदयस्य संस्कृत वर्ग योजितवती और प्रवेश परिचय परीक्षायाम् उत्तीर्णवती। मम संस्कृत वार्तालाप सामर्थ्यमपि स्वल्पमेव वर्धितुं प्रयत्नं करोमि। अस्तु, उत्तमं। भवती अपि कोलम्बस् नगरे अस्मि। अस्तु, उत्तमम्। अस्तु, अनन्तरं भानु महोदय, भवान् वदति वा? नमस्कारेभ्यः। मम नाम भानुः। अहं हैदराबाद नगरे वसामि। 2 वर्षद्वयं पूर्वं संस्कृतभारत्याः कावेरी शिबिरे गतवान्। तत्र इमर्शन् माध्यमेन संस्कृते फार्मल् रूपेण परिचयं प्राप्तवान्। अनन्तरं चिन्मया मिशन् द्वारा एकां कक्षायां अपि संस्कृतज्ञानं प्राप्तवान्। गतसंवत्सरस्य कावेरी शिबिरे लक्ष्मण महोदय इति एकः छात्रः एकस्य छात्रस्य परिचयम् अभवत्। सः एव आर्षसेवाकेन्द्रस्य विषयं सूचितवान्।
अनन्तरं लता कक्षायां शिक्षणं प्राप्तवान्। इदानीं तु मालती कक्षायाम् अस्मि। अस्तु महोदय, इदानीं भवान् हैदराबाद् नगरे अस्ति वा? आम् आम् महोदय। उत्तमम् उत्तमम्। अस्तु, गङ्गोत्री महोदय भवती वदति वा? नमस्कारः, नमः सर्वेभ्यः। मम नाम गङ्गोत्री, अहं मैसूरुनगरे वसामि। गतवर्षात् जयकुमार महोदयस्य कक्षायाः सहायेन अहं संस्कृत अभ्यासं पुनरारभ्य कृतवती। सम्भाषण ज्ञानं समृद्धार्थम् अहं प्रयत्नं कृतवती। अस्तु, धन्यवादः। उत्तमं महोदय, धन्यवादः। अग्रे जनेव महोदय भवान् वदति वा? वदामि। अहमपि संस्कृतभारती छात्रः। तृतीयस्तरे पठामि अद्य। अधुना अहं दृष्टवान् भानुः तथा भवान् अपि अहं कावेरी शिबिरे दृष्टवान्। सो अहमपि प्रयत्नं करोमि सम्भाषणं कर्तुं। मम अध्यापिका सम्यक् अस्ति। तया सहायेन अहम् अपि मम ज्ञानमपि सावधानतया वर्तते। अधुना तृतीयस्तरे कर्मणि प्रयोगः अस्ति। अहं सन्धि किञ्चित् कृतवान्। साधारण स्वरसन्धि, किञ्चित् व्यञ्जनसन्धि अपि ज्ञानम् अस्ति। प्रथमस्तर द्वितीयस्तर पुस्तकं, द्वितीयस्तर अपि पुस्तकं कृतवान्। अभ्यासम् अपि कृतवान्। तद्वारा मम ज्ञानं वर्धति इति अहं मन्ये। अहमपि अत्र तत्र प्रभाषणं अस्ति चेत् अहं शृणोमि। यत्र यत्र संस्कृतम् अस्ति तत्र तत्र अहं संयोजनं कर्तुं प्रयत्नं करोमि। उत्तमं महोदय। भवान् इदानीं कुत्र वसति? लास् एञ्जलस् नगरे अस्मि। लास् एञ्जलस् नगरे। उत्तमम् उत्तमं। भवान् केरलादेशीयः वा? अहं स्मरामि कावेरी शिबिरात्। उत्तमम्। अस्तु, धन्यवादः जने महोदय। अग्रे गच्छामः। माया शंकर महोदय, भवती कृपया वक्तुं शक्नोति वा? नमः सर्वेभ्यः। मम नाम माया, अहं दुबै नगरे वसामि। 2 वर्षपूर्व अहं संस्कृतभारत्याः सम्भाषणं शिबिरं गतवती। तदनन्तरम् अहम् एका प्रैवेट् अध्यापिका तः संस्कृतव्याकरणं किञ्चित् पठितवती। ऑनलाइन मध्ये अपि बहु रिसोर्सेस् अहं पठितुं प्रयत्नं करोमि, परन्तु अहं परीक्षा न लिखितवती। अस्तु, उत्तमं। धन्यवादः। धन्यवादः। भवती व्याकरणविषये पठति इत्युक्ते कम् अंशं पठति? प्रथमस्तरे अहं विभक्ति, लकारः, किञ्चित् कर्मणि, आत्मनेपदे क्रियापदम् इत्यादि पठितवती। अस्तु, उत्तमम् उत्तमं,
धन्यवादः महोदय। धन्यवादः। अस्तु, अग्रे मोहिनी महोदय भवती वदति वा? सर्वेभ्यः नमस्कारः। मम नाम मोहिनी। अहं कोलम्बस् नगरे वसामि। 2 वर्षे 2 years ago अहं लता कक्षायां जयकुमार तः संस्कृतं पठामि स्म। अहं वार्तालापं कर्तुं प्रयत्नं करोमि, किन्तु I can't do it properly. Sorry. न सम्यक् एव करोति भवती, सम्यक् एव करोति। भवती अपि कोलम्बस् नगरे वसति किल? आम्। अस्तु, उत्तमम्। अग्रे नन्दिनी महोदय भवती किञ्चित् वदति वा? अस्तु, भवत्याः ध्वनिः न श्रूयते। अन्म्यूट् कृत्वा वदतु नन्दिनी महोदय। श्रूयते वा? इदानीं श्रूयते वा? इदानीं श्रूयते। नमस्ते सर्वेभ्यः। अहं नन्दिनी, मधुरै नगरे वसति। अहं वर्षद्वयं पूर्वं संस्कृतं पठितुम् आरम्भं कृतवती। पूर्वकाले मम संस्कृतं पूर्वकाले अहं व्याकरणमेव पठितवती, अथवा भाषणं किञ्चित् क्लेशः एव अस्ति मम। अक्षरज्ञानकेन्द्रम् अहं वर्षद्वयं पूर्वं योजितवती इति मन्ये। I've also written both exams in Sanskrit. उत्तमं, धन्यवादः नन्दिनी महोदय। अग्रे परमेश्वरन् वर्य भवान् किञ्चित् वदति वा? नमः सर्वेभ्यः। मम नाम परमेश्वरन् अस्मि। अहं सम्प्रति मुम्बै नगरे वसामि। मम विद्यालय अभ्यासः केरलदेशे आसीत्। तदा अहं किञ्चित् संस्कृतं पठितवान्। वर्षद्वयात् पूर्वम् अहं संस्कृतभारत्याः प्रतालयं द्वारा परीक्षां लिखितवान्, परन्तु तदा अहं स्वयमेव पठित्वा लिखितवान्। अहं चिन्तयामि मम अभ्यासं सम्यक् नास्ति इति चिन्तयित्वा अहम् इदानीं सस्यकक्ष्यां योजितवान्। परन्तु अहं मम अनुभवः अस्ति चेत् अहम् अग्रे पठितुम् इच्छामि। ततः भानुमहोदय उक्तवान् कक्षायाम् आगच्छतु। अतः अहम् इदानीं मालदीकक्षां योजितवान्। अहमपि भाषणं कर्तुं सम्यक् भाषणं कर्तुं न शक्नोमि, परन्तु प्रयत्नं करोमि। निरन्तरं प्रयत्नं करणीयम् इति मम चिन्ता। अतः अहं कक्षामध्ये योजितवान्। अहं ईमेल् द्वारा जयकुमार महोदयः सन्देशं प्राप्तवान्। अतः अहं कक्षां योजितवान्। उत्तमं महोदय। भवान् कुत्र वसति इति उक्तवान्? इदानीम् अहं बम्बै नगरे वसामि। अस्तु अस्तु, उत्तमं, धन्यवादः महोदय। भवतः भाषणं बहु सम्यक् एव अस्ति। अस्तु, अग्रे राम जानकीरामन् महोदय कृपया किञ्चित् वदति वा? नमः सर्वेभ्यः। मम नाम रामः, पूर्णनाम रामसुन्दर जानकीरामन् इति। 4 वर्षेभ्यः पूर्वं संस्कृत पठनम् आरब्धं कृतवान्।
बाल्यकाले किमपि संस्कृतपठनं नास्ति, अतः प्रथमस्तरे प्रथमस्तरे द्विवर्षं पठितवान्। किञ्चित् दृढं कृत्वा अग्रे गच्छामि इति चिन्तयित्वा तदनन्तरं फ्रीमाण्ट् नगरस्य संस्कृतभारत्याः एव अहं पठामि। सम्भाषणं प्रयत्नं करणीयम् इति चिन्तयित्वा एव अहं मालती कक्षायां पञ्चीकरणं कृतं मया। मम किञ्चित् व्याकरणविषये अधिकं ज्ञानम् आवश्यकम् इति चिन्तयामि। सन्धिविषये इति चिन्तयित्वा एव मालति पुनः एकवारं पठामि इति चिन्तयित्वा पञ्चीकरणं कृतं मया। अस्तु, धन्यवादः महोदय। भवान् इदानीं फ्रीमाण्ट् नगरे वसति किल? कालिफोर्निया राज्ये। फ्रीमाण्ट् नगरे अधुना वसामि। उत्तमम् उत्तमम्। अस्तु, धन्यवादः। आम्, अस्यां कक्षायां वयं व्याकरण अंशान् पठामः। सम्भाषणस्य अपि वर्धनं भवति निश्चयेन। अतः आशासे यत् एषा कक्षा उपयोगी भवति इति। अस्तु, अग्रे सन्दीप महोदय, भवान् किञ्चित् वदति वा? नमः सर्वेभ्यः। मम नाम सन्दीपः देशमुख। अहं नाशिक नगरे वसामि। अहं यान्त्रिकी अभियन्ता अस्मि। एकं स्वस्यं यन्त्रागारम् अहं चालयामि। सार्धद्वाभ्यां वर्षाभ्यां पूर्वं मम संस्कृतस्य अध्ययनम् आरब्धम्। अनन्तरं तदा संस्कृत भारती इति संस्थायाः परिचयः जातः। तर्हि तदा संस्कृत सम्भाषण शिबिरं मया कृतं। तस्मात् परं सर्वं संस्कृतमेव प्रचलति मम जीवने। तदा एव फेस्बुक माध्यमेन हर्षसेवाकेन्द्रम् इति संस्थया सह सम्बन्धः आगतः। तर्हि तदा सस्यम् इति कक्षायाम् अहं पञ्जीयनं कृतवान्। सस्यं तदनन्तरं गतवर्षे लता इति पाठ्यक्रमः अपि पठितवान्। जयकुमार महोदय अस्मान् पाठितवन्तः। तदनन्तरं संस्कृत भारत्या अधुना कार्यकर्तारूपेण अहं कार्यं करोमि। तत्र मम शिक्षक प्रशिक्षणं वर्गम् अपि गतवर्षे जातम्। अनन्तरं अधुना नियमितरूपेण अहं संस्कृत भारती मध्ये शिक्षकरूपेण अभियाने भागं गृह्णामि। अस्मिन् वर्षे एकम् अन्यं दायित्वमपि स्वीकृतवान्, नाम हर्षसेवाकेन्द्रं लता कक्षा श्वः आरभ्य अहं चालयिष्यामि। यथाशक्ति यथा बुद्धि अहं प्रयत्नं करोमि, नाम तस्या कक्षायाः चालनार्थम्। अनन्तरं परीक्षामाध्यमेन नाम संस्कृत भारत्याः प्रवेशपरीक्षायां उत्तीर्णितवान्। अनन्तरं राष्ट्रीय संस्कृत यः पूर्वः राष्ट्रीय संस्कृत संस्थान इति नामधेयम् आसीत्, अधुना सेंट्रल संस्कृत यूनिवर्सिटी नाम राष्ट्रीय संस्कृत महाविद्यालय इति नाम्ना प्रचलति। तत्र प्रथमा द्वितीया इति द्वे परीक्षे अहम् उत्तीर्णितवान्। अधुना अत्र मालती कक्षायां पञ्जीयनं कृत्वा महान् सन्तोषः अनुभवामि। तर्हि उत्साहेन अत्र आगत्य प्रतीक्षमानः अस्मि। हैवत् महोदय, अहं
उत्साहेन अत्र मालती कक्षायां मालती कक्षा आगत्य अहं प्रतीक्षमानः अस्मि। धन्यवादः। अस्तु, धन्यवादः सन्दीप महोदय। अहम् आशासे पुनः यत् भवतः अपेक्षानुगुणं भवति एषा कक्षा इति। सन्दीप महोदयः अस्माकं लता कक्षां पाठयति। प्रायः भानु महोदयः अपि अस्माकं सस्यं कक्षां पाठयति। सन्दीप महोदयः अस्माकं इन हाउस संभाषणं एक्सपर्ट इति वदामः। सः संस्कृतसम्भाषणे तस्य निपुणता अस्ति। अहं चिन्तयामि प्रायः अग्रे सम्भाषणवर्गाः अपि भवेयुः इति अग्रे वयं पश्यामः अस्माकं सम्भाषणवर्धनाय। सन्दीप महोदयः चालयति। अस्तु, अग्रे शारदा महोदये भवती किञ्चित् वक्तुम् इच्छति वा? सम्भाषणम् अहं मदुरैनगरात् फिनिक्स् आगतवती। मम पुत्रः सह वसामि। लता गतवर्षे लता शिक्षणं प्राप्तवती। इदानीं मालती कक्षा योजितवती। सम्भाषणमेव बहु कठिनम् अस्ति। दोषः अस्ति चेत् क्षम्यताम्। अहं प्रयत्नं करोमि सम्भाषणं कर्तुं। बहु इच्छामि, प्रयत्नम् अपि करोमि। कृपया वदतु महोदय। जयकुमार महोदयस्य सहायेन परिचय उत्तीर्णवती परीक्षा उत्तीर्णवती। संभाषणं what to say, I don't know. अस्तु अस्तु, भवती बहु सम्यक् वदति। अत्र बहवः जनाः वदन्ति अहं संस्कृते वक्तुं न शक्नोमि, भाषणं कठिनम् इति, परन्तु ते तथापि बहु सम्यक् एव वदन्ति। अहं न जानामि किमर्थम् एवं वदन्ति इति। अस्तु, धन्यवादः महोदये। इदानीम् अग्रे सुनीता महोदये भवती किञ्चित् वदति वा? सर्वेभ्यः, मम नाम सुनीता। अहं कोलम्बस् नगरे ओहायो राष्ट्रे वसामि। अहं संस्कृतं विद्यालये प्रायः न पठितवती। वर्षद्वयात् पूर्वं जयकुमार महोदयस्य कक्षे योजितवती, सस्यमौर्लता कक्षायां। संस्कृते सम्भाषणं करोमि न शक्यते, बहु संकोचितवती, परन्तु प्रयत्नं करोमि, जस्ट लाइक अदर्स। अस्तु, उत्तमं। भवती अपि कोलम्बस् नगरे वसति किल? आम्, अहं कोलम्बस् नगरे वसामि। उत्तमम् उत्तमम्। अस्तु, अग्रे उमा मीनाक्षी महोदये भवती किञ्चित् वदति वा? मम नाम उमा मीनाक्षी।
अहं बाम्बे नगरे वसामि. I am associated with Sanskrit Bharati. Okay, पाठयामि अपि गीतासोपानवर्गं चालयामि अत्र. अन्य किम्? भवती भवत्याः संस्कृतपरिचयः कदा अभवत्? कियत् पठति? संस्कृतभारत्याः गीतासोपानवर्गे अहं प्रवेशं कृतवती. तदनन्तरमेव मम संस्कृतविषये किञ्चित् ज्ञानम् अभवत्. तत्पूर्वं किमपि न ज्ञातवती. अस्तु अस्तु. कारणं मम किं पठनपाठनं सर्वं तु आङ्ग्लभाषायामेव आसीत्. संस्कृतविषये तु किमपि न ज्ञातवती. संस्कृतभारत्याः एका ईमेल् प्राप्तवती याहू ग्रूप् माध्यमेन. साक्षात् गीतासोपानवर्गे प्रवेशं कृतवती. कारणं तत्र मम गुरु सुब्रह्मण्यं महोदयः परीक्षा कृतवान्, अहं श्लोकं वक्तुं शक्नोमि वा न. तदनन्तरम् उक्तवान् ओके आगच्छतु. तदा अहम् आरम्भं कृतवती. तदनन्तरम् एकवर्षानन्तरं सार्ध एकवर्षानन्तरं सः एव उक्तवान् भवती पाठयितुम् आरम्भं करोतु, तदा भवत्याः कौशलं वर्धिष्यति इति. अतः पाठनकार्यमपि आरम्भम् अभवत्. ओके, बहु उत्तमं, बहु उत्तमं. धन्यवादः महोदय. अस्तु, सर्वेषां परिचयः अभवत् इति मन्ये. इदानीं जयकुमार महोदयः भवान् आर्षसेवाकेन्द्रस्य किञ्चित् परिचयं करोति वा? महोदय, अनुराधा आनन्द इति अस्तु अस्तु. आम् आम् आम्, इदानीमेव पश्यामि. क्षम्यताम्, अहं पूर्वं न दृष्टवान्. अनुराधा महोदय, नमस्कारः. भवती किञ्चित् वदति वा? श्रूयते वा? आम्, श्रूयते. अहम् अनुराधा. सम्भाषणे बहु न अहं चेन्नै नगरे वसामि. 8 पूर्वेभ्यः वर्षेभ्यः अहं मम संस्कृत परिचयम् अभवत्. संस्कृतश्री इति एकः इन्स्टिट्यूट् अत्र अस्ति. तत्र अहं गत्वा परिचय I did that. बहु इच्छामि संस्कृतं. मधुरा भाषा, मन्त्रध्वनि मम बहु स्वीट् मन्त्रध्वनि. सम्भाषणार्थम् अहं इयं कक्षा योजितवती. समासविषये, सन्धिविषये, उपमा, बहु वेरी इंट्रेस्टेड सम्भाषणार्थम् अपि. दोषाः बहवः मम भाषणे अस्ति अधुना. क्षम्यताम्. फॉर द opportunity, thank you. अस्तु अस्तु, चिन्ता नास्ति. भवती बहु सम्यक् एव वदति. भाषणम् अभ्यासेन आगच्छति निश्चयेन. अस्तु, अस्मिन् स्तरे वयं समासविषये अथवा उपमा विषये तावत् न पठामः. प्रायः सः अग्रिम स्तरस्य पाठः, परन्तु तादृशाः अंशाः आगच्छन्ति. In this class also we will touch upon a few similar topics. Mostly I'm interested in the Sambhashanam and the
what do you call the parichayam and this thing. Thank you so much. अस्तु, धन्यवादः धन्यवादः। अस्तु, इतोपि जनाः न सन्ति इति चिन्तयामि। जयकुमार महोदय, भवान् इदानीं वक्तुम् इच्छति वा किञ्चित्? धन्यवादः महोदय। श्रूयते वा? आम्, श्रूयते। अस्तु। सर्वेभ्यः नमस्कारः। महान् सन्तोषः भवन्तं दृष्ट्वा। पूर्वं मम परिचय तु प्रायः सर्वे जानन्ति, ये न जानन्ति। अहम् अत्र कोयम्बत्तूर् नगरे वसामि। मम मातापितरौ अत्र स्तः। तौ अहं पालयन् अस्मि अत्र। अनन्तरं मध्ये मध्ये किञ्चित् शास्त्रपठनमपि कर्तुं प्रयत्नं करोमि। पूर्वं 1995, 96, 97 काले अहं स्वामी दयानन्द सरस्वती महाभागतः अहं शास्त्रपठनम् इत्युक्ते किम् इति किञ्चित् अहम् आरब्धवान् तत्र ईश्वरकृपया। तदनन्तरं भगवद्गीता, उपनिषद् इत्यादि विषयान् पठितुम् इष्टवान्। तदा यदा अहं पठन् आसम् तदा आदिशङ्कर इति एकं चलनचित्रम् आसीत्। जानन्ति वा? आदिशङ्करः इति, आदिशङ्कराचार्य इति। अय्यर्, तस्य नाम किं? जीवी अय्यर्। जीवी अय्यर् महोदयस्य चलनचित्रम् आसीत्। यदा तदहं दृष्टवान् तदा तत्र बालकः आदिशङ्कराचार्यः, बालकः शङ्करः अपि संस्कृते एव वदति। तत्र अहं तु किञ्चित् मम मनसि प्रश्नः उत्पन्नः। अस्माकं उपनिषत् तु संस्कृतभाषायाम् अस्ति, वेदाः तु संस्कृतभाषायामेव सन्ति। कालिदासः तस्य सर्वान् काव्यान् तु तत्र संस्कृतभाषायामेव सः लिखितवान्। अनन्तरं चाणक्यः अर्थशास्त्रं संस्कृतभाषायामेव लिखितवान्। पैथागरस् थीरम् इति वयं श्रुतवन्तः। बौद्धायनः महर्षि सूत्रे संस्कृतभाषायामेव लिखितवान्। आदिशङ्कराचार्यः अपि संस्कृतभाषायां वदति, लिखितवान् अपि। भगवद्गीतायाः भाष्यम्, उपनिषदः भाष्यम् इत्यादि। अतः मनसि चिन्ता एवम् आसीत्। Everybody spoke in Sanskrit. Everybody wrote in Sanskrit. So how come I don't know Sanskrit? Iti manasi. Anantaram Samskrita Bharati api prayah dashakadvaya purva 2 decades ago. Te prayah tasya purvam api Krishna Shastri Mahodaya etad संस्थां स्थापयित्वा सः उत्तमं कार्यं कृतवान्। तत्र यदा अहम् अमेरिकादेशे आसम् तत्र एकः पत्रं दृष्टवान्। लर्न् टु स्पीक् संस्कृतम् इन् 1 week इति। मनसि किञ्चित् ऐ वास् अ बिट् शाक्ड्। हौ केन् यू स्पीक् संस्कृतम् इन् 1 week इति। तत्र शिबिरे अहं योजयित्वा अनन्तरं वयं सर्वे मिलित्वा अपि तत्र ह्यूस्टन् नगरे वयं मिलित्वा पठितवन्तः। इदानीम् आर्षसेवा केन्द्रम् इति अस्माकं गुरुकृपया अस्माकं संस्था अस्ति। तत्र एवमस्ति, संस्कृतं तु पठनीयमेव, पाठनीयमपि इति अस्माकं मनसि सङ्कल्पः अस्ति। किन्तु संस्कृतं तु साध्यवस्तु वा साधनवस्तु वा इति प्रश्नः अस्ति। इस् इट् एन् एण्ड् इन् इट् सेल्फ् आर् इस् इट् ए मीन्स् फार् एन् एण्ड् इति प्रश्नः अस्ति खलु। अतः अस्माकं मनसि एवम् अस्ति, संस्कृतं तु साधनम् अस्ति, साधनवस्तु अस्ति, न तु साध्यः। नाट् फार् द सेक् आफ् लर्निङ्ग् वी लर्न् एण्ड् देन् वी यूस् इट्। सर्वे
यदा अस्माकं मालतीकक्षायां पञ्जीकृतवन्तः तदा भवन्तः सर्वे उक्तवन्तः अपि अहम् उपनिषदं पठितुम् इच्छामि, अस्माकं शास्त्रं पठितुम् इच्छामि, सम्यक् अस्माकं श्लोकान् इत्यादि श्लोकानाम् अर्थान् सम्यक् ज्ञातुम् इच्छामि इति भवन्तः लिखितवन्तः। अतः अत्र संस्कृतमाध्यमेन वयं संस्कृतं पठामः इति सङ्कल्पः अस्ति। किमर्थं संस्कृतमाध्यमं, किमर्थम् आङ्ग्लभाषायां संस्कृतं न पठितुं शक्नुमः वा इति प्रश्नः अस्ति चेत् तदपि कर्तुं शक्नुमः। अस्माकं पूर्वजाः एवमेव पठितवन्तः आङ्ग्लभाषायां। थ्रू द मीडियम् आफ् इंग्लिश दे हैव लर्न्ड संस्कृत। किन्तु अत्र so by listening to hearing these words again and again, पुनः पुनः श्रवणेन, संस्कृत शब्दानां श्रवणेन अस्माकं मनसि अपि किञ्चित् आसक्तिः उत्पन्नः भवति। अनन्तरं become more practical. संस्कृत यदि मैक्स म्यूलर भवन गच्छति भवति वा, जर्मन ज्ञातुं किं तत्र जर्मन भाषायामेव पाठयन्ति, न तु आङ्ग्लभाषायां। they don't teach German in English language, they teach German only in German language. महाविद्यालये यदा अहं पठन् आसं तदा फ्रेंच भाषाम् अहं पठितवान्। तत्र अध्यापकः फ्रेंच भाषायामेव वदति सः। So he enters the classroom and says, "Écoutez les oiseaux. Écoutez les oiseaux." Kim, listen to the birds. What are they telling you? Like that he used to talk. And so I was impressed at that time also. अतः अहं हायवर्ड् महोदयम् अपि सः अत्र मालतीकक्षां पाठयितुम् उत्सुकः आसीत्। अतः तस्य प्रति मम हार्दिक धन्यवादाः। भवन्तः सर्वे उत्साहेन अत्र आगतवन्तः। Feel free to give us feedback. Feel free to write to me. निस्सङ्कोचेन पत्रं लिखतु, सङ्केतं प्रेषयतु। वयम् अत्र एव स्मः। इदानीं we can't run away anywhere because of this corona विषाणुतः कुत्रापि गन्तुमपि न शक्नुमः। अतः भवन्तः अत्र आगत्य चिन्तारहितः भवन्तु इति अस्माकम् आचार्यान् प्रार्थ्य, अस्माकं सरस्वती देवीमपि प्रार्थ्य अहं भवद्भ्यः धन्यवादान् प्रेषयामि। धन्यवादः महोदय, हायवर्ड् महोदय। बहु धन्यवादः जयकुमार महोदय। जयकुमार महोदयः अस्माकं आर्षसेवा केन्द्रस्य संस्थापकः अस्ति। सः संस्कृतं पाठयति, परन्तु अन्याः कक्षाः अपि पाठयति, भगवद्गीता इत्यादि। भवताम् आसक्तिः तस्मिन् विषये अस्ति चेत् कृपया तं पृच्छतु। अस्तु, धन्यवादः जयकुमार महोदय। वयम् इदानीं किं कुर्मः? पूर्वेक्षिताः अंशाः के वाट् आर् द प्रीरेक्विसिट्स् एतस्य वर्गस्य, अपि च अस्मिन् वर्गे किं पठामः इति किञ्चित् संक्षिप्तरूपेण पश्यामः। अस्तु, पुनः अहम् इदानीं गन्तुम् इच्छामि। भवतः पर्मिशन् आवश्यकः। अस्तु महोदय, धन्यवादः। सर्वेभ्यः धन्यवादः। धन्यवादः महोदय। अस्तु, अहं किञ्चित् स्क्रीन् शेर् करोमि। अस्तु, अत्र किं पठामः? पूर्व अपेक्षिताः अंशाः के वाट् आर् द प्रीरेक्विसिट्स् इति
किञ्चित् पश्यामः. So this was actually prepared to help students choose the class. परन्तु अत्र अहम् एतत् दर्शयामि. मुख्यः अस्तु, अहं वस्तुतः अत्र लिखामि. So there are three important facets, broadly speaking, in संस्कृतं. अस्तु, संस्कृतविषये न, अस्माकं पाठ्यक्रमस्य विषये. व्याकरणं प्रयोगः अन्य विषयाः, मिसलेनियस् टॉपिक्स किम् इति अहं वदामि. अस्तु, संस्कृत व्याकरणं बहु बृहत् अस्ति. अहं एतस्याः कक्षायाः अपेक्षा काः इति वदामि. द रिक्वैर्मेण्ट्स् फार् दिस् कोर्स् अहं वदामि. व्याकरणविषये स्थूलतया वयं किं विभक्तिविषये जानीमः. विभक्तिः विषये जानीमः. तत्र स्वरान्तशब्दाः, रामशब्दः, हरिशब्दः, पुल्लिङ्गे, स्त्रीलिङ्गे, नपुंसकलिङ्गे, अपि च कांश्चन हलन्तशब्दानामपि ज्ञानं. हलन्तशब्दाः इत्युक्ते किं बृहत्, मरुत्, एवं तकारान्त, नकारान्त, मन्त्रिन् इति तादृशः शब्दाः. सो मुख्यः अंशः विभक्तिः. सप्तविभक्तयः सन्ति. प्रथमा विभक्तिः, विभक्तेः प्रभृतिः सप्तमी विभक्तिपर्यन्तं. तस्य प्रयोगः, तासां प्रयोगाः कुत्र कुत्र भवन्ति, वाट् इस् द यूस् आफ् प्रथमा विभक्ति, द्वितीया विभक्ति इति अंशाः सन्ति. एकः अंशः. तदनन्तरं क्रिया विषये विभक्ति विषये तु अत्र दिस् इस् फार् नौन्स् अब्जेक्टिव्स् एवं. क्रिया इत्युक्ते वर्ब्स्. क्रिया विषये वयं लकाराः के पूर्वस्तरेषु प्रायः वयं कांश्चन लकारान् पठितवन्तः. लट् इति प्रायः वयं जानीमः. लट्, लङ्, लोट्, ऋट्, विधिलिङ्ग्. विधिलिङ्ग्. इतोपि लकाराः सन्ति, परन्तु एते सर्वे लकाराः इदानीम् अस्माकं कृते पर्याप्ताः भवन्ति. लकाराः. अत्र विभक्तिविषये इतोपि एकः अंशः अस्ति, विशेषण विशेष्यभावः इति. प्रायः वयं जानीमः अब्जेक्टिव् नौन् मैचिंग. तत्र उन्नतः बालकः, उन्नता बालिका, उन्नतं सस्यं, तथा the matching of the form of the adjective and the verb. एषः एकः अंशः. ततः परं किं प्रत्ययाः, suffixes
the suffixes that are added to words with different meanings. Atra प्रायः वयं सर्वे जानीमः तुमुन् ल्यप्त्वा एतत् सर्वं वयं जानीमः कार्यं कृत्वा कार्यं कर्तुम् अथवा कार्यं अस्तु तत्र किमपि विकार्य तथा ल्यप् एतानि रूपाणि सन्ति एवं वयं अग्रे अपि इतोपि कांश्चन प्रत्ययान् पठितवन्तः ते सन्ति अनीयर् तव्यत् अथवा तव्य अपि च तवतु वयं सर्वे प्रायः जानीमः सः पठितवान् तत्र पठितवान् इति उक्तवतु प्रत्ययः तव्यत् अनीयर् कार्यं करणीयं पाठः पठनीयः अथवा पठितव्यः तत्र अनीयर् तव्यत् इति प्रत्ययद्वयम् अस्ति कृत प्रत्ययः मया पाठं पठितम् इति भूतकाले आगच्छति मया पाठं पठितं मया पाठः पठितः तादृश प्रयोगः इक्तप्रत्ययस्य एवं एतावत् पर्यन्तं वयं दृष्टवन्तः व्याकरणस्य विषये इतोपि एकः अस्ति क्रियाशब्दस्य सम्बद्धः विषयः कर्मणि प्रयोगः कर्मणि प्रयोगः पैसिव् वॉइस इति वदामः अहं पाठं पठामि अथवा मया पाठः पठ्यते इति तस्य कर्मणि प्रयोगरूपम् अस्ति कर्मणि प्रयोगे एतेषां सर्वेषामपि लकाराणां रूपाणि कथं भवन्ति इत्यपि ज्ञातवन्तः how the forms of all of these will change in कर्मणि प्रयोग अपि च वयं जानीमः तस्मात् पूर्वम् मया वक्तव्यम् आसीत् परस्मै आत्मने परस्मै इत्युक्ते पठति पठतः पठन्ति तादृशरूपाणि आत्मने वन्दते वन्देते वन्दन्ते तादृशानि रूपाणि एतत् सर्वं प्रायः वयं दृष्टवन्तः अस्तु अपि च अस्तु अहम् अत्र गत्वा अस्तु व्याकरणस्य विषये एते अंशाः सन्ति पूर्वमेव वयं पठितवन्तः भवन्तः एतान् सर्वान् अंशान् न जानन्ति चेदपि चिन्तां मा कुर्वन्तु we will revise all of these again do not worry if you do not know a couple of these but you should have a broad idea sthulataya parichayah bhavet you should have a broad introduction to these topics I mean if you do not understand many of these then you might talk to Sandeep Mahodaya and look at whether you should attend the Lata Kaksha instead, if that will be more useful for you. Astu. Idanim Vyakaranam Astu. Vyakaranam Shabdanam Nirmanartham, how to frame words, how to parse words. Tata. Parantu Bhasha Prayogaha. We need to use them in language or use this knowledge. Tadartham एकः अंशः अस्ति अन्वयरचना श्लोकाः सन्ति
कमपि श्लोकं पश्यामः चेत् तत्र शब्दाः समन्वयः न अथवा अन्वयाः न भवन्ति. They don't follow in sequence. तेषां क्रमः तु भिन्नः भवेत्. इदानीम् उदाहरणार्थम् अहं ह्यः एव एकं श्लोकं दृष्टवान्. क्षम्यतां, किमपि अभवत् वा? श्रूयते महोदय? भवान् म्यूट् मध्ये अस्ति. क्षम्यतां, किमपि अभवत्. इदानीं श्रूयते वा? श्रूयते महोदय. अस्तु. अन्वयरच अहं ह्यः एकं श्लोकं पठितवान्. रामायणे यदा रामः अस्तु युद्धकाण्डे युद्धः समाप्तः भवति. रावणः मारितः आसीत्. रावणः मृतः. रामः लक्ष्मणः तु परस्परं सम्भाषणं कुरुतः. लक्ष्मणः रामाय पृच्छति, हे राम, वयं इदानीं लङ्कायां स्मः, लङ्काराज्ये स्मः. रावणः परिचितः. भवान् एव एतस्य राज्यस्य राजा अस्ति. अतः किमर्थम् अत्र एव स्थित्वा वासं न कुर्मः? किमर्थं पुनः अयोध्यां प्रति गच्छामः? अत्र एव भवामः किल? अत्र बहु सुन्दरम् अस्ति सर्वम् इति लक्ष्मणः रामं पृच्छति. He asks, why do we need to go back? अत्र एव वसामः किल इति. रामः उत्तरं ददाति. सः किं वदति? स्वर्गादपि करिष्यसि. आम् आम्. अपि स्वर्णमयी लंका मे न लक्ष्मण रोचते. अपि च जननी जन्मभूमिश्च स्वर्गादपि गरीयसी इति. एवं श्लोकः अस्ति. श्लोकं दृष्ट्वा एतस्य अर्थः कः इति कथं जानीमः? कथं जानीमः एषः अर्थः कः इति? तदर्थं शब्दानां योग्यः क्रमः आवश्यकः. You need the appropriate order of the words. अत्र पश्यन्ति चेत् मे न रोचते, मे न रोचते. मे कः अथवा किं न रोचते? मे स्वर्णमयी लंका न रोचते. अपि च हे लक्ष्मण इति सः वदति. अत्र पश्यन्तु, अत्र क्रमः भिन्नः अस्ति. एतं क्रमं अवगन्तुं सुलभः नास्ति. अतः एवं लिखामः in an easy to understand form. एतस्य नाम अस्ति अन्वयरचना. How to reorder the words in a shloka or any text in a prose form for easier understanding. एकः अंशः अन्वयरचना.
प्रयोगस्य अंशः। अपि च अस्माकं संस्कृत संभाषणे संभाषणमपि एकः प्रयोगः एव, संस्कृतस्य भाषायाः एकः प्रयोगः। एतत् सर्वं स्थूलतया पूर्वं दृष्टवन्तः। So even if you do not know Anvaya Rachana or haven't heard of it before, Chintam ma kurvantu. As long as you understand most of these concepts, you can follow this class without trouble. अपि च अन्ये विषयाः अस्तु, अहम् अत्र पुनः अत्र गच्छामि। अत्र एतद् वयं दृष्टवन्तः विभक्तिविषये, लकारविषये, इक्तवतु, त्वातुमुन्, एतत् सर्वम्। अपि च द्वितीये स्तरे विशेषणविशेष्यभावः, सन्धिविषये एकः अंशः अस्ति, सन्धिविषये, व्याकरणविषये बद्धः सन्धिः। सन्धिः इत्युक्ते शब्दानां योजनार्थं कथं कुर्मः इति पाठः। तत्र विभागत्रयम् अस्ति, स्वरसन्धयः, व्यञ्जनसन्धयः, विसर्गसन्धयः। स्वरसन्धिं वयं प्रायः जानीमः, देव आलय, देवालय, तादृश प्रयोगः तत्र वयं जानीमः। महाऋषिः, महर्षिः। विसर्गसन्धिं अपि वयं प्रायः जानीमः, दृष्टवन्तः। even if we do not recognize it as विसर्गसन्धि। नमस्ते इति वदामः, तत्र वस्तुतः नमः ते इति पदद्वयम् अस्ति। ताभ्याम् अस्तु, तयोः योजनेन नमस्ते इति प्राप्यते। व्यञ्जनसन्धिः, व्यञ्जनसन्धिः अथवा हल् सन्धिः, wherever there is a halanta at the end of the first word, then it is a व्यञ्जन सन्धिः। व्यञ्जन सन्धिं वयम् अस्तु, व्यञ्जन विसर्ग सन्धिं प्रायः पूर्वं न जानीमः चेदपि चिन्तां मा कुर्वन्तु। स्वरसन्धि विषये किञ्चित् ज्ञानं भवतां सर्वेषां भवति इति चिन्तयामि। अस्तु, स्वरसन्धि, or if you understand the basics, it is sufficient. अस्तु, अन्वय क्रमः, अन्वय रचना, passive voice, विधिलिङ्ग्, उक्त। इदानीम् एतस्मिन् स्तरे किं किं पठामः इति किञ्चित् परिशीलयामः। मालती इति कक्षायां किं किं पठामः। मालती इति कक्षायाः उद्देशः, as I mentioned, तादृशाः नूतनाः पाठाः न सन्ति। There are not so many new topics. यथा प्रवेशपरीक्षयोः परीक्षयोः वयम् अंशान् ज्ञातवन्तः, तावन्तः पाठाः, नूतनाः पाठाः अत्र न सन्ति। अत्र कांश्चन एव नूतनाः पाठाः सन्ति, परन्तु अत्र मुख्यः अंशः अस्ति प्रयोगः। पूर्वपठितानाम् अंशानां प्रयोगः कथं, कुत्र करणीयः, कथं करणीयः, एवं how to bring all of the things we have learnt in the first two levels will be presented in Malati in actual language, actual usage, katham bhavati iti. Tathapi कांचन नूतनान् पाठान् अपि पठामः।
नूतनाः पाठाः के इत्युक्ते इतोपि कांश्चन प्रत्ययान् पठामः। प्रत्ययाः के नूतनाः प्रत्ययाः अत्र शत्रु शानच् इति अपि च इतोपि सन्ति अग्रे पठामः यत् न्यत् इति अग्रे पठामः। अपि च व्यञ्जनसन्धिं पठामः। सति सप्तमी इति एकः बहु मुख्यः प्रयोगः अस्ति। सति सप्तमी अथवा सत्सप्तमी रामे वनं गते सति दशरथः मृतः तादृशः प्रयोगः तदपि पठामः। तं प्रयोगमपि पठामः। अन्वयक्रम विषये इतोपि पश्यामः। प्रौढप्रयोगान् वयं पश्यामः। अपि च लौकिकन्यायाः इति एकः अंशः अस्ति। लौकिकन्यायः इत्युक्ते इडियम्स्। वयं आङ्ग्लभाषायाम् उदाहरणार्थम् अहं वदामि। किं किक द बकेट इति वदामः, परन्तु तस्य अर्थः तु किं प्राणं त्यजति तादृशः अर्थः। how there is no connection between the usage and what it means. तादृशाः प्रयोगाः संस्कृते अपि सन्ति। they are called न्यायाः, लौकिकन्यायाः इति। तादृशान् प्रयोगान् अपि वयं पश्यामः। एते सर्वे नूतनाः पाठाः। इदानीं किञ्चित् अहं लाजिस्टिक्स् विषये वदामि। एषा कक्षा अस्तु, अद्य वयं ये भारतदेशे सन्ति तेषां कृते गुरुवासरः भवति। अत्र US देशे बुधवासरः सायंकाले। परन्तु the weekly timing for this class will be not today but the next day. It will be Friday morning at 7:15 a.m. IST, which is Thursday evening US time. We will be meeting for our weekly classes. अहं थर्स्डे नास्ति वा महोदय? अद्य थर्स्डे अस्ति भारतदेशे। आमाम्, अग्रिमसप्ताहे आरभ्य थर्स्डे अस्ति, US टाइम थर्स्डे अस्ति। आम् आम् आम्। So just for the orientation we decided a different timing. परन्तु अग्रिमात् सप्ताहात् आरभ्य क्षम्यताम्, अनिष्टः ध्वनिः आगच्छति कुत्रापि, कृपया म्यूट् कुर्वन्तु। परन्तु अग्रिमात् सप्ताहात् फ्रैडे IST अथवा थर्स्डे US टाइम मध्ये भवति। You will get an email with details of the other details of the course, including the textbook to follow. The main textbook is अहं screen share stop करोमि। शिक्षा इति संस्कृतभारत्याः पुस्तकम् अस्ति, तृतीयस्तरपुस्तकम् अस्ति, दूरस्थशिक्षणम्। You can get this from Samskrita Bharati. Please let us know if you have trouble obtaining it, but you can order it online depending on where you are, and they will deliver it. The lectures, these lectures will be uploaded on YouTube weekly. There will be homeworks, different kinds of homeworks. Tat sarvam aham agrimayam kakshayam vadami.
सो इदानीं समयः जातः भवतां प्रश्नाः सन्ति चेत् इदानीं कृपया पृच्छन्तु So tomorrow no class. No class tomorrow. No class tomorrow, परन्तु अग्रिमात् सप्ताहात् आरभ्य there will be a WhatsApp group created and all of you will be added to it. We can communicate any changes or anything else there. And one more thing, using the chat here, atra chat asti, please send me your emails. I know you're registered for the course, but if you send me your emails here, I will send you the email with further instructions or details of the class. अतः कृपया प्रेषयन्तु, मह्यं प्रेषयन्तु. अस्तु, अन्ये प्रश्नाः सन्ति? महोदय, अभ्यासाः सन्ति वा? कथम् अस्ति पठनक्रमं? गृहपाठाः भवन्ति, कक्षायामपि वयम् अभ्यासान् कुर्मः. It is somewhat free form depending on your interest. अहं आगामि कक्षायां वक्ष्यामि एतस्मिन् विषये. अस्तु, तर्हि कृपया सर्वे चैट् मध्ये भवतां ईमेल संकेतं प्रेषयन्तु. इदानीं वयं मङ्गलश्लोकम् उक्त्वा कक्षां समापयामः. अस्तु, अहं मङ्गलश्लोकं वदामि. ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते. ॐ शान्ति शान्ति शान्तिः. हरिः ॐ. श्री गुरुभ्यो नमः. हरिः ॐ. अस्तु, सर्वेभ्यो धन्यवादाः. अग्रिमे सप्ताहे पुनः मिलामः. धन्यवादः. पुनर्मिलामः. धन्यवादः हैवर्त् महोदय. धन्यवादः. एतस्य कक्षायाः अपि ध्वनिमुद्रणं स्थापयिष्यति वा? आम् आम्, ध्वनिमुद्रणं भवति. अहं स्थापयित्वा तस्य लिङ्क् अपि ईमेल् द्वारा प्रेषयामि. धन्यवादः. धन्यवादः. शुभदिनं. अस्माकं कृते शुभदिनं. भवतः कृते तु कदाचित् शुभरात्रि. शुभरात्रि. धन्यवादः. धन्यवादः. भाग्या महोदय, सुनीता महोदय, मोहिनी महोदय, कथं सन्ति सर्वे?